श्रीमद्भगवद्गीता। ओम श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयं प्रवक्ष्यामि ज्ञानाज्ञानमुत्तमं यज्ञात्मा मुनयः सर्वे परां सिद्धमितो गताः। इदं ज्ञानमुपाश्रितं मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तया संभवत्या तासां ब्रह्मयोनिर्बीजप्रदः पिता। सत्त्वं रजस्तमिति गुणाः प्रकृतिसम्भवाः निबन्धन्ति महाबाहो देहे देहिनमव्ययम्। तत्त्वसङ्गनिर्मलत्वात् प्रकाशकमनायं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चाणग। रजोरागात्मकं विद्धि तृष्णासङ्ग समुद्भवं तनिबध्नाति कौन्तेय कर्मसङ्गेन देहिनं। तमस्त्वज्ञानज्ञ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निन्द्राभिस्तानि बध्नाति भारत। सत्त्वं सुखे रजयति रजः कर्माणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयति। रजस्तमश्चाभियूय सत्त्वं भवति भारत। रजस्सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्याद् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां क्षमास्पृहा रज्जेतानि जायन्ते विरोधी भरतर्षभ। अप्रकाशोञ्च प्रवृत्तिञ्च प्रमादो मोह एव च। तमस्यैतानि जायन्ते विद्ये कुरुनन्दन। यदा तत्त्वे प्रवृत्ते तु प्रलयं याति भूदेहभूत् तदोत्तमा विदा लोकनमला प्रतिपद्यते। रजसि प्रलयं गत्वा सकर्मसङ्गीषु जायते तथा प्रलयस्तमसि मूढयोनिषु जायते। कर्मणि सुकृतस्याहुः सात्विकं कर्म निर्मलफलं रजस्तं फलं दुःखं ज्ञानं तमसा फलं। सत्त्वान् जायते ज्ञानं रजसो लोभ एव च। प्रमादमोहो तमसो भवतो ज्ञानमेव च। उदरं गच्छन्ति सत्त्वता मध्ये तिष्ठन्ति राजसा। जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। ज्ञानं गुणेभ्यः कर्तार यदा दृष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावसोऽधिगच्छति। गुणानेतान्यतीन्द्रियैः देमसमुद्रवान् जन्मजरा दुःखे विमुक्तो मूत्रमुष्णुते। सर्जुन उवाच केलिंस्त्रीन् गुणानेता नातीतो भवति प्रभो किमाचारां कथञ्चैता स्त्रीणां गुणनिवर्तते। श्रीभगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न देष्टि समरुत्तानि न निवृत्ताति काङ्क्षति। उदासीनवदासीनो गुणैरेव न विचाल्यते। गुणा वर्तन्ते इत्येव यो तिष्ठति नेङ्गते। समदुःखसुखस्वत्वं समलोष्टाश्मकाञ्चना तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दास्तु संस्तुति। मानापमानयोस्तुल्यो मित्रपरीक्षयो सर्वारम्भपरित्यागी गुणातीता सौच्यते। माचयव्याभिचारेण भक्तियोगेन सेवते। समगुणान् सन्मत्ति ते त्वान् ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठामृतं स्यावस्य च शाश्वतश्च धर्मस्य सुखस्यैकान्तिकस्य च। ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयो विभागो नाम चतुर्दशोऽध्यायः। हरये नमः हरये नमः हरये नमः। श्रीकृष्णार्पणमस्तु।